स्तोत्रमजष्ट विश्वम् सुप्त प्रबुद्ध इव नाद भवत्प्रपन्नः तस्यापवर्ग्य शरणं तव पादमूलम् विस्मर्यते हृदमिधा कथमार्तबन्धो नूनं विमुष्टमदयस्तव मायया ते ये त्वां भवाप्यय विमोचनम् अन्यहेतो अर्चन्ति कल्पकतरुं कुलपोपभोग्यम् इच्छन्ति यत्स्पर्शजं निरयेऽपि नृणाम् या निर्वृतिस्तनुभृतां तव पादपद्माध्यानात् भवज्जनकदा श्रवणीयमास्यात् सा ब्रह्मणि स्वमहिमन्यभिरागमाभूत् किं त्वन्तकासि लुलितात् पततां विमानात् भक्तिं मुहुः प्रवहनां त्वयि मे प्रसङ्गो भूयात् अनन्ता महदा मम दाशयानां येनाञ्जसोल्बणम् उरुव्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृत पानमत्रः तेन स्मरन्त्यतितरां प्रियमीशमत्यम् ये चान्वदः सुतसुहृद्गृहवित्तदारा ये त्वज्जनाभा भवदीयपदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः तिर्यं नगद्विजसरीसृपदेवदैत्य मत्यादिभिः परिचितं सदसन्विशेषम् रूपं स्तविष्टमजते महदाद्यनेकम् नादः परं परमवेद्मि न यत्र वादः कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृक् आनन्दसहस्तदङ्गे यन्नाभिसिन्धुरुमकाञ्चन लोकपद्मा गर्भेद्युमान् भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्तपरिशुद्ध विबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवांस्त्यधीशः यद्बुद्ध्यवस्थितिम् अखण्डितया स्वदृष्ट्या द्रष्टास्तिदावदिमको व्यतिरिक्तास्ते यस्मिन् विरुद्धगणयो यदिशं पतन्ति विद्यालयो विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेव अनन्तमाद्यम् आनन्दमात्रम् अविकारमहं प्रपद्ये सत्याशिषो हि भगवंस्तव पादपद्मम् आशीस्तदानुभजतः पुरुषार्थमूर्ते अप्येवमन्य भगवान् परिपादिदीनान् पार्श्वे वत्सलम् अनुग्रहकातरोऽस्मान् गोपिका